अग्निमभिभवते अग्निमभिसम्भवते अन्तरिक्षात्पवते अन्तरिक्षमभिभवते अन्तरिक्षमभिसम्भवते आदित्यात्पवते आदित्यमभिभवते आदित्यमभिसम्भवते योऽपवते दिवमभिभवते दिवमभिसम्भवते दिग्भवते दिशोऽभिभवते दिशोऽभिसम्भवते प्राण एव भूत्वा पुरस्ताद्भागे तस्मात् पुरस्ताद्वाङ्गम् सर्वाः प्रजाः प्रतिबन्धन्ते प्राणो हि प्रियः प्रजानां प्राण इव प्रियः प्रजानां भवति य एवं वेद स वा एषः प्राण एव अथ दक्षिणो वाति। राम जय जय राम श्रीराम जय जय राम श्रीराम जय जय राम श्रीराम जय जय राम श्रीराम जय जय राम श्रीराम